स्वदं तपाशाङ्कुशरत्नपात्रम् करे दधानोऽखरिणीलगात्रः रक्तां शुको रत्नकिरीटमौलिभूत्यै सदा मे द्विमुखो गणेशः पक्वचूतफलपुष्पमञ्जरी चेक्षुदण्डतिरमोदकैः सह उद्वकन् परशुमस्तु ते नमः श्रीसमृद्धियुत हेमपिङ्गळ पाशाङ्कुशापूपकपित्थजम्बूनीलाब्जदाडिमी वीणाशाली गुञ्जक्षसूत्रकम् दधदुच्छिष्ठ नामायम् गणेश पातु मे च कः गजास्यं रक्ताम्बरम् सकल दुःखहरम् गणेशम् ध्यायेगत्प्रसन्नमखिलाभरणाभिरामम् पाशाङ्कुशौ कल्पलतां विषाण् दधत्त स्वशुण्डाहितबीजपूरः रक्तस्त्रिनेत्रस्तरुणेन्द्रमौलिका रोति मुखो वतान् अभयभरदहस्तः पाशदन्ताक्षमाला शृणि परशु मुद्गरं मोदकं च ಫಲಮಧಿಗತ ಸಿಂಹ ಪಂಚಮತಂಗವಕ್ ಗಣಪತಿರತಿಗೌರ ಪಾತು ಹೇರಂ ಬಿಭ್ರಾಣ ಶುಕೀೀಜರಕಿಳನ್ ಮಾಣಿಕ್ಯ कुम्भाङ्कुशान् पाशुं कल्पलतां च खड्गविलसज्योतिः सुधा निर्झरः श्यामेनाथसरोरुरुकेण सहितं देवी द्वयं चान्तिके लक्ष्मी लक्ष्मीगणेशोऽन्वातात् हस्तीन्द्राननमिन्दुचूडमरुणच्छायं त्रिनेत्रं रस आश्विष्टं प्रियया स पद्मकरया स्वङ्गस्थया सन्तदं बीजापूरकतेक्षुकार्मुकलशक्रापाशोल्पलव्रीह्यग्रस्व विषाणरत्नकलशा हस्तैर्वकन्तं भजे पाशाङ्कुशस्वतन्ताम्ब्रफलवानाघुपाकनः विघ्नं शङ्कुनः सर्वं रक्तवर्णो विनायकः पाशाङ्कुशापूपकुठारदन्तचत्कारा कृतवराङ्गुलीयकं पीतप्रभं कल्पतरोरुधस्थं भजामि नृप्तोपपदं गणेशम् ಕಲ್ಕಾರಿ ಕಮಲೇಕ್ಷುಕಜಾ ಬಾಣದೋಹದಿ ಕನಕೋಜ್ವಲಾಂಗ ಆಲಿಂಗನೋ ಜತಕರಿಗಷ್ಟ್ಯಾಹರಿವ್ಯಾಕೋದು ಶುಭಮೂರ್ಧ ಗಣಾ ಮೇ रक्नागरागांशुक कुसुमयुतस्तुन्दिलश्चन्द्रमौलिः रत्नैर्युक्तस्त्रिभिर्वामनकरचरणो बीजपूरन्दयानः हस्ताद्राकृत्तमपाशाङ्कुशरवरतो नागवक्त्रो हि भूषो देवः पद्मासनस्थो भवतु सुखकरो भूतये विघ्नराजः सिंदूरं अभिभाननं त्रिनयनं हस्ते च पाशां बिभ्रानां सातिन्दुमौलिं भजे पुष्ट्याशिष्टतनं ध्वजाग्रकरयो पद्मो तद्योन्या हितपाणि मातव गजेन्द्रवदनं साक्षाचलत्कर्णसुचामरं हेमवर्णं चतुर्बाकुम्पाशाङ्कुशधरं वरं स्वदन्तं दक्षिणे हस्ते समे त्वाम्रफलं तथा पुष्करे मोदकं चैव धारयन्तमनुस्मरेत् त्रिपाशां कुशकर पलातां सुतंतस्च बीज पूरे युत है शशि गजवदन हवा सुरभूषण है दीपेधां ब्रह्मदुदर है पवन हकर ध्रदकामल है, है।, है। सादास्तु में हरिदाभं हरिद्राभं चतुर्भागं हरिद्रवदनं प्रभुं पाशाङ्कुशधरं देवं मोदकं दन्तमेव च भक्तादयप्रदातारं वन्दे विघ्नविनाशनं लम्बोदरं श्यामतं गणेशं कुठारमक्षस्रजमूर्ध्वगात्रम् सल्लड्डुकं दन्तमधः वामे वामेतराभ्यां च दधानमिठे मिठे पाशां कुश स्वदन्ताम्ब्रफलवानाख्यवाहनः विघ्नं निहन्तु न शोण्डसृष्टिदक्षो विनायकः कल्दामुज बीजपूरकगदादन्तेक्षुचापसुमम् mm -hmm. कल् रामुजबीजपूरकगदादन्तेक्षु चापसुमं बिभ्राणो मणिकुम्भशालिकलशं पाशं सृणिं चाब्जकम् गौराङ्ग्या रुचिरारविन्दकर्या देव्या समालिङ्गितः शोणाङ्गः शुभमाता नोतु भजतामुद्दण्डविघ्नेश्वरः पाशाङ्कुशदन्तजम्बुदयानः रक्तांशुको गणपतिर्मुदे स्यादृणमोचकः च रत्नपात्रम् स्वदन्तकं धत्ते करैर्विखराजो डुण्डि नामुदे स्तु नः स्वदन्तपाशाङ्कुश रत्नपात्रं करैर्दधानो हरिणीलगात्र रक्तां शुको रत्नकिरीटमूलिभूते सदा मे द्विमुखो गणेशः श्रीमत्तिक्षशिखाङ्कुशाक्ष वरदान् दक्षे दधानः करैपाशं चामृतपूर्णकुम्भमभयं वामे दयानामुद्रापीठम् स्वर्णमयारविन्दविलसत्कर्णिका भासुरे स्वासीनस्त्रिमुगः पलाशरुचिरो नागाननः पातु नः वीणां दक्षे विधत्ते ಚರತ್ನಕಂ ಸನ್ಮಂಜರಿಂ ಚಾಮುಂಡ ಸನ್ಮೃಗೇಂದ್ರವದನ ಶಂಕೇಂದ್ರ ಗೌರವ ಶುಭೋ ದಿದ್ರತ್ನ ನಿಭಾಶುಕೋ ಗಣಪತಿ ಪಾಯತ್ಸನ भिरामो बालार्कभश्चन्द्र नीलांशुकाढ्यः पाशे चुक्षान् योगदण्डम् दधानोपायान् नित्यम् योगविघ्नेशरो नः तप्त काञ्चन महत्तनुः दीप्ताङ्कुशम् शरम् चाक्षं दन्तं दक्षे वखन् करैः वामे पाशम् कार्मुकम् चलताम् जम्बु दधत्करैः रक्तांशुकः सदा भया दुर्गा गणपतिर्मुदे बाला कारुणकान्तिर्वामे बालाम् वहन्नङ्गैलसदिन्दीवरहस्ता गौरान्दीयं रत्नशोभाठ्यं दक्षेऽङ्गुश वरदानो वामे पाशं च पायसं पात्रं नीलां शुकलसमानः पीठे पद्मागो तिष्ठन् सङ्कटहरणपायात् सङ्कटपुगाद्गजाननो नित्यम्

गुडपायस धारिणं शरश्चन्द्रा भव पूषं भजे भक्तगणातिपम् वेतालशक्ति शरकार्मुखचक्र खड्ग खड्गङ्गमुद्गर गदाङ्कुरनागपाशां शूलं च कुन्त परशुध्वजमुद्वहन्तं वीरं गणेशमरुणं सततं नमामि पाशा पूप कपिथजम्बू स्वतन्त शालिष्वमपि स्वहस्तैः दत्ते सदा यस्तरुणा रुणावहायात्स युष्मां सरुणो गणेशः आधिगदे हरिताङ्गयिष्टिं परस्पराशिष्टघटिप्रदेशम् सन्ध्या ऋणम् भयापहम् शक्तिगणेशमीढे